ओम मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासेषु अव्ययीभावसमासप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे अष्टमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टमे पाठे आदौ तावत् तत्र अन्यपदार्थे च संज्ञायाम् इति सूत्रस्थः विचारः कृतः। तत्र सम्यक् ज्ञायते इति संज्ञा तत्र उक्तं यत् विभाषा अधिकारेऽपि वाक्येन संज्ञा अनवगमात् इह नित्यसमासः इति। नित्यसमासः भवति उन्मत्तगङ्गम् इत्यादिषु, यतोहि वाक्येन संज्ञा न गम्यते इति। ततः लोहितगङ्गम् इत्यपि उदाहरणान्तरं दृष्टं। समासान्ताः इति अधिकारसूत्रं पठितं। तत्रोक्तं यत् इत्यधिकृत्य नाम अधुना समासान्तप्रत्ययाः वक्ष्यन्ते। तत्र अव्ययीभावसमासात् विधीयन्ते कतिपये प्रत्ययाः, ते अत्र पठिताः समासान्ताः। तत्र टच् इति समासान्तप्रत्ययविधायकं सूत्रम् अव्ययीभावे शरत्प्रभृतिभ्यः इति सूत्रं पठितं। तत्र शरदादिभ्यः टच् स्यात् समासान्तः अव्ययीभावे इति सूत्रस्य अर्थः दृष्टः। शरदः समीपम् उपशरदम् इति उदाहरणं साधितं। ततश्च प्रतिविपाशम् इत्यपि उदाहरणं साधितं। ततश्च शरद् विपाश अनस् मनस् उपानः दिव् हिमवत् अनडुः दिश दृश विश चेतस चतुर् त्यद् तद् यद् कियत् जराया जरस च इति गणसूत्रमपि एकं पठितम्। अपि च केचन एते शब्दाः अस्मिन् गणे पठिताः, अस्मिन् गणसूत्रे अस्मिन् गणे क्षन्तव्यः शरदादिगणे पठिताः शब्दाः दृष्टाः पठिताः गणपाठे। उपजरसम् इति रूपं साधितं। ततः प्रतिपरसामानुभ्योक्षणः इति वार्तिकं पठितं। यस्येति च प्रत्यक्षम् अक्षणः परमिति विग्रहे समासान्तविधानसामर्थ्यात् अव्ययीभावः इति अस्माभिः सिद्धान्तः पठितः। परोक्षैरिति निपातनात् परस्य औकारादेशः परोक्षम्। एवं खलु। परोक्षा क्रिया इत्यादि तु अर्ष आद्यचि समक्षम् अन्वक्षम्। नाम अर्ष आद्यत्वात् न अच्त्वात् मधुवर्थे विधीयते यः अच् तदन्तत्वात् परोक्षा इति अपि सिद्ध्यति। ततः नस्तद्धिते नैव ततः पूर्वम् अनश्च इति सूत्रं पठितम्। अन्नन्तात् अव्ययीभावात् टच् स्यात् इति तस्य अर्थः दृष्टः। तत्रैव नस्तद्धिते इति सूत्रं पठितं। नान्तस्य भस्य टेर्लोपः स्यात् तद्धिते इति तस्य अर्थः दृष्टः। उपराजम् अध्यात्मम् इति उदाहरणद्वयं साधितं। ततः नपुंसकादन्यतरस्याम् इति सूत्रं पठितुम् आरब्धम्। इदं च सूत्रं पठ्यमानम् अस्ति। ततः तत्र सूत्रस्य अर्थः दृष्टः। अन्नन्तं यत् क्लीबं तदन्तात् अव्ययीभावात् टज् वा स्यात् इति अर्थः दृष्टः। उपचर्म इति
विकल्पेन उदाहरणद्वयमत्र साधयिष्यते अस्माभिः। अस्य सूत्रस्य अर्थः तु द्रष्टव्यः वर्तते। नाम गतपाठे अर्थः न दृष्टः, सूत्रविषये विशेषाः कतिपये दृष्टाः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अध्यात्ममिति आत्मनीत्यर्थः विभक्त्यर्थे अव्ययीभावः शेषं पूर्ववत् नपुंसकादन्यतरस्याम् अ इत्यनुवृत्तं नपुंसकस्य विशेषणं तदन्तविधिः अन्नन्तात् क्लीबादिति लब्धं तेन अव्ययीभावे इत्यनुवृत्तं पञ्चम्या विपरिणतं विशेष्यते तदन्तविधिः इति एतावत्पर्यन्तश्च भागः अस्माभिः व्याख्यायां दृष्टः। अयम् अष्टमः पाठः अव्ययीभावसमासप्रकरणस्य सम्पन्नः अस्माकं क्रमे। अधुना तावत् अस्य प्रकरणस्य अव्ययीभावसमासप्रकरणस्य नवमः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र व्याख्याता यत् कथयति तत् पश्यामः। कथयति तदाह अन्नन्तादिति मूले किमुक्तम्? अन्नन्तं यत् क्लीबं तदन्तात् अव्ययीभावात् टच् वा स्यात्, तद् विकल्पेन स्यात् इति। उपचर्मेति इति तत्र रूपद्वयम् अस्माभिः साध्यते। कथं विग्रहः? चर्मणः समीपम् इत्यर्थः इति कथयति। सामीप्ये उप इति अव्ययस्य अव्ययीभावः, टचिटिलोपः अम्भावः, तदभावे उपचर्मेति रूपम्। एवं खलु, सरलः एव विषयः इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अधुना वयम् अग्रिमं सूत्रमत्र पठामः। सूत्रं भवति नदीपौर्णमास्याग्रहायणीभ्यः इति। तत्र सूत्रे द्वे पदे नैव, सूत्रे एकमेव पदमस्ति, नदीपौर्णमास्याग्रहायणीभ्यः इति। पदमिदं पञ्चमी विभक्तेः बहुवचनान्तं वर्तते। सम्यक्। नदी च पौर्णमासी च आग्रहायणी च, नदीपौर्णमास्याग्रहायण्यः तेभ्यः, नदीपौर्णमास्याग्रहायणीभ्यः इति पञ्चमी विभक्ते बहुवचनान्तमिदम्। एवं खलु। अत्र समासान्ताः इति अनुवर्तते। किञ्च अन्यतरस्याम्, कुतः नपुंसकादन्यतरस्याम् इत्यतः अनुवर्तते। अव्ययीभावे तत्र किं तत्सूत्रम्? अव्ययीभावे शरत्प्रभृतिभ्यः इत्यतः अव्ययीभावे इत्यनुवर्तते। टच् राजाः सखिभ्यश्टच् इत्यतः टच् इति च अनुवर्तते। एवं किल। कथयति व्याख्याता शेषपूर्णेन सूत्रं व्याचष्टे वाटज् स्यात्, वाटजिति इति कथयति। एवं खलु। अग्रे कथयति अन्यतरस्यामिति टजिति च अनुवर्तते इति भावः, तदुक्तमेव। अग्रे कथयति नदी पौर्णमासी आग्रहायणी एतदन्तात् अव्ययीभावसमासात्, नाम यस्य अन्ते नदी इति शब्दः भवति, पौर्णमासी इति भवति, आग्रहायणी इति भवति, तादृशात् समासान्तात्, नाम तादृशात् अव्ययीभावात् टज् वा स्यात्, नाम विकल्पेन टच् इति प्रत्ययः भवति। एवं खलु। ततः अग्रे उच्यते अत्र नदीसंज्ञकस्य न ग्रहणम्। एवं खलु।
पौर्णमास्याग्रहायणी ग्रहणात् लिङ्गात्। यदि नदीसंज्ञकस्य ग्रहणं भवति स्म तर्हि पौर्णमासी आग्रहायणी इत्यनयोः कुतः ग्रहणं कर्तव्यम्? अनयोः अपि नदीसंज्ञा भवत्येव खलु। अतः ज्ञायते यत् अत्र नदीशब्दः, नदीशब्दस्य स्वस्य रूपम् अत्र गृह्यते, न तु नदीसंज्ञकः शब्दः विवक्षितः इति भावः। सम्यक्। अग्रे कथयति उपनदम्, कथयति नद्याः समीपमित्यर्थः। सामीप्ये उप इत्यस्य अव्ययीभावसमासः, एवं खलु। नद्याः समीपे विग्रहः, लौकिकविग्रहः, अलौकिकविग्रहः कथं? नदी उप इति अव्ययं विभक्ति इत्यादिना समासः। अन्याः प्रक्रियाः अस्माभिः ज्ञायन्ते एव। टच् नाम समासान्तः टच् भवति केन? नदी पौर्णमास्याग्रहायणिभ्यः इत्यनेन। यस्येतिकारलोपः उपनदशब्दात् सुप् अम्भावः इति भावः। सम्यक्। अतः उपनद इति भवति। उपनदी इति मूले अस्ति खलु, उपनदी कथयति टजभावे रूपं, नाम यस्मिन् लोके टज् न भवति तर्हि उपनदी इति ह्रस्वः कथं कथयति? नपुंसकह्रस्वः। यतोहि अव्ययीभावस्य नपुंसकसंज्ञा अपि अस्ति खलु, पूर्वं विहिता खलु, अव्ययीभावश्च इत्येव सूत्रान्तरं खलु। अतः नपुंसकह्रस्वो भवति। अतः अत्र उपनदी इति भवति। कथयति अव्ययादाप्सुपः इति लुकु, अधिहरि इत्यादिषु तथा, एवं खलु। अग्रे उपपौर्णमासं, मूले उदाहृतं खलु, उपपौर्णमासम् उपपौर्णमासी। कथयति पौर्णमास्याः समीपमित्यर्थः। ततः कथयति टचि उपनदम् इति वद्रूपम्। उपपौर्णमासी इति टजभावे रूपं। कथयति एवम् उपाग्रहायणम् उपाग्रहायणि इति ज्ञेयम्, एवं खलु। मूले दत्तमस्ति खलु उपाग्रहायणं, टचः पक्षे इदं रूपम्। उपाग्रहायणि इति टजभावपक्षे रूपं, विग्रहादिकं तु पूर्वदेव। अग्रे हायनम् अस्याः आग्रहायणी मार्गशीर्षपौर्णमासी, एवं खलु। मार्गशीर्षपौर्णमास्याः नाम पौर्णमास्याः कृते उच्यते आग्रहायणी। अत ऊर्ध्वं मकरायनप्रवृत्त्या उदगयनप्रवृत्तेः नाम कालविशेषः सूच्यमानः अस्ति। उदगयनादिः एव हि संवत्सरस्यादिः। अयने द्वे गतिरुदग्दक्षिणार्कस्य वत्सरः इति प्रसिद्धेः। पौर्णमासी विषये उच्यते, तावदेव। अस्तु। अग्रे सूत्रं भवति झयः इति। सूत्रे अस्मिन् एकमेव पदं भवति, झयः। तदिदं च पदं पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र अव्ययीभावे षड्वृत्तिभ्यः इत्यतः अव्ययीभावे इति पञ्चम्या विपरिणम्य लभ्यते। पश्यन्तु कथयति व्याख्याता। झया अव्ययीभावे इत्यनुवृत्तं पञ्चम्या विपरिणतन् विशेष्यते तदन्तविधिः अन्यतरस्याम् इति टजिति चानुवर्तते। नाम नपुंसकादन्यतरस्याम् इति इत्यतः अन्यतरस्यां राजः सखिभ्यष्टचि इत्यतः टच् इति च अनुवर्तते। ततः प्रत्ययः परश्च तद्धिताः समासान्ताः इति एते अपि अधिकाराः अत्र अनुवर्तन्ते। सम्यक्। तत्र कथयति तदाह झयन्तादिति मूलेऽवलोकने। झयन्ताद् अव्ययीभावात् टज्वा स्यात्। झयन्ताद् अव्ययीभावात् टच् इति प्रत्ययः भवति, विकल्पेन भवति इत्युच्यते। सम्यक्। अतः उदाह्रियते उपसमिधम् उपसमितु इति। कथं विग्रहः? तदेव तत्र समिधः समीपं, समिधः मीन्स् उप इति अलौकिकविग्रहः। अव्ययं विभक्ति इत्यादिना समासः प्रातिपदिकं सुलुक् समासान्तप्रत्यये पक्षे उपसमिधम् इति भवति। तदभावे उपसमित् नाम विकल्पेन चत्वेन उपसमित् इति प्रयोगः अपि लभ्यते इति एतावानेव विशेषः अत्र वर्तते। इदानीं अव्ययीभावसमासान्तविधायकसूत्रेषु
इतोपि अन्यदेकं सूत्रमत्र पठ्यमानं वर्तते प्रकरणे अत्र अन्तिमं च सूत्रं गिरेश्च सेनकस्य इति गिरेः इति पञ्चम्यन्तं वर्तते च इति अव्ययं सेनकस्य इति षष्ठ्यन्तं पदं भवति सम्यक् तदेव प्रकृतेपि समासान्ताः तद्धिताः प्रातिपदिकात् प्रत्ययः परश्च अन्यतरस्यां टच् अन्यतरस्याम् इति नपुंसकात् अन्यतरस्याम् इत्यतः राजः हस्तकिपिष्टजितितः टच् अव्ययीभावे शरदुर्वृत्तिभ्यः इत्यतः अव्ययीभावे इति च अनुवर्तते कथयति सेनको नामाचार्यः कश्चन आचार्यः तस्य नाम सेनकः इति सूत्रार्थः उच्यते मूले अवलोकने गिर्यन्तात् अव्ययीभावात् टज् वा स्यात् गिर्यन्तात् अव्ययीभावात् विकल्पेन टच् प्रत्ययः भवति सम्यक् तत्र सेनकग्रहणं पूजार्थम् इति कथयति कुतः पूजार्थं नाम सम्माननार्थं कुतः विकल्पार्थं कुतो न कथयति अन्यतरस्यां ग्रहणानुवृत्त्यैव विकल्पसिद्धेरिति भावः अन्यतरस्यां विलभ्यते एव खलु अतः का वापेक्षा अतः तथापि सेनकग्रहणं कृतम् इति पूजार्थं सम्माननार्थं नाम सोऽपि एतं विषयं कथयति अतः तस्यापि ससम्मानं समरणम् अत्र कृतम् इति भावः उपगिरम् उपगिरि इति उदाहरणमस्ति गिर्यन्तः शब्दः उपगिरम् उपगिरि गिरेः समीपम् उपगिरम् इति उपगिरि इत्यपि भवति ततः पक्षे उपगिरं तद् गिरि इति यस्य इत्यनेन इकारलोपः भवति अन्या प्रक्रिया सर्वापि पूर्ववत् उपगिरि इति तदभावपक्षे इदम् अन्यत् च रूपम् एकं भवति सम्यक् एवं खलु गिरेः समीपमित्यर्थः कथयति टचि यस्य यदि इकारलोपः अम्भावः इह सेनकग्रहणात् नदीपौर्णमासी ग्रहायणेभ्यः इत्यत्र झयः इत्यत्र च अन्यतरस्यां ग्रहणं नानुवर्तते केचन इत्थं व्याख्यान्ति भवतु मूले उच्यते इत्यव्ययीभावसमासप्रकरणं सम्पन्नं सम्यक् व्याख्याता च कथयति इति श्रीमद्वासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदीव्याख्यायां बालमनोरमाख्यायाम् अव्ययीभावसमासप्रकरणं सम्पन्नम् इति प्रकरणस्य अस्य अत्र सम्पन्नता जाता सम्यक् एवञ्च अद्यतनपाठः अपि अत्रैव अस्माभिः उपसंह्रियते यतोहि प्रकरणसमाप्तिः वर्तते अग्रिमपाठे तत्पुरुषारम्भः भविष्यति मङ्गलं कुर्मः मुनित्रयं नमस्कृत्य लुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च अव्ययीभावसमासप्रकरणस्य 9मः एष पाठः अस्माकं क्रमे सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः